पावनं कमावे। गोपिका जीवन स्मरण गोविंदा सद्गुरुनाथ महाराज की जय। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। वरदे सुन्दराकारं सदैकप्रियदर्शनम् अज्ञाननाशकं देवं सद्गुरुं मुरलीधरं मुरलीमण्डितकरकमलं मुनिजनमोहनं यत्यस्तपादं वनमालाधारिणं प्रेमभक्तमण्डलनित्यकीर्तितं श्रीप्रेमिकवरदं नाश्रयेऽहं। संसारसागरे भग्नं दीनमां करुणानिधे धर्ममोहपीडिताङ्गं मामुद्धर भवान्नमात्। श्रीमद्भागवताभ्योऽयं प्रत्यक्षः कृष्णैर्वहि स्वीकृतोऽस्ति मया नाथः मुख्यर्थं भवसागरे। मनोरथो मदीयोऽयं सफलः सदातया निर्विघ्नेन कर्तव्यो दासोऽहं तव केशव। शुद्धरूपप्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथा प्रकाशेन मदज्ञानं विनाशय। जन्माद्यस्य यतोऽन्वयात् इतरतश्चार्थेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृतां यथा विनिमयो यत्र त्रिसर्गो मृषा दानास्येन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोचितकैतवोऽत्रपरमो निर्मत्सराणासतां वेद्यं वास्तवम् अत्र वस्तुनिष्ठं तावत्त्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परमेश्वरः सत्यो विद्यते शुश्रूषुभिः दर्शनात् निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयम् मुहुरहो रसिका भूरिभावुकाः। यं प्रभजन्तम् अनुपेतमपेतकृत्यं द्वैपायनो विरहार्जुभाव पुत्रेति तन्मयता गर्भो अभिहेतुः तं सर्वभूतहितं हिमानतोऽस्मि। यस्वभावम् अखिलं श्रीसारमेयम् अनगाधदीपम् अदितिशतं तमोन्दं संसारिणां करुणयापूरितं तं व्यासशूलम् उपयामि गुरुं मुनीनां। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्द